अथ श्री आंजनेय नवरत्नमाला स्तोत्रम्। ओं ततो रावणनीताया सीताया शत्रुकर्षणः येष पदमन्वेष्टुं चारणाचरिते पथि यस्य त्वेतानि चत्वारि वानरेन्द्र यथा तव स्मृतिर्मतिर्धृतिर्दाक्षं सकर्मसु न सीदति अनिर्वेदश्रियो मूलम् अनिर्वेदः परं सुखम् अनिर्वेदो हि सततं सर्वार्थेषु प्रवर्तकः। नमोऽस्तु रामाय च लक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यः नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। प्रियान्न सम्भवेत् दुःखम् अप्रियादधिकं भयं ताभ्यां हि ये वियुज्यन्ते नमस्तेषां महात्मनः। रामः कमलपत्राक्षः सर्वसत्त्वमनो